शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शीक्षाम्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तश्रीशाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथातस्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अथाधिप्रम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अथराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इतीमामहासंहिताः य एवमेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोके यश्चन्दसा मृजभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना वासागुंसिममगावश्च
पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सा निस्वाहा श्रेयावस्य सोसा निस्वाहा तन्त्वा भगप्रविश स्वाहा तस्मा भगप्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहन्त्वैरुजे स्वाहा यथा प्रवतायन्ते यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्थीं माहाचमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिपुंसि महीयन्ते भूरिति वा रुचः भुव इति सामानि सुवरिति यजोपुंसि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः तायो वेदा स वेद ब्रह्मा सर्वेऽस्मै देवा बलिमा वहन्ति स य एषोऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दं
शान्ति समृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षञ्जोर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक चर्मपुंसर्गस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचत पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तेनैव पान्तः शृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ते ओमिति नामानि गायन्ते ओगुंशोमिति शस्त्राणि शगुंसन्ते ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसूति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नुवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्यायप्रवचने च सत्यं च स्वाध्यायप्रवचने च तपश्च स्वाध्यायप्रवचने च दमश्च स्वाध्यायप्रवचने च शमश्च स्वाध्यायप्रवचने च अग्नयश्च स्वाध्यायप्रवचने च अग्निहोत्रं च स्वाध्यायप्रवचने च अतिथयश्च स्वाध्यायप्रवचने च मानुषं च स्वाध्यायप्रवचने च प्रजा च स्वाध्यायप्रवचने च प्रजनश्च स्वाध्यायप्रवचने च प्रजातिश्च स्वाध्यायप्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्यायप्रवचने वेति नाको मौद्गल्यः तद्धितपः सद्धितपः अहं वृक्षस्य रेरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणपुंसवर्चसम् सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनूच्चाचार्योऽन्ते वासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमारुत्य प्रजातन्तुं मा व्यवच्छेत्सेः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्येन प्रमदितव्यम् स्वाध्यायप्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि
यान्यस्माकं सचरितानि तानि त्वयोपास्यानि नो इतराणि ये के चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषद एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मावीत तद्वक्तारमावीत आवीर्वाम् आवीद्वक्तारम् ॐ शान्तिः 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 सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं मुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्नेनैव जीवन्ति अथैनदभियञ्जन्तरः अन्नगुह्यभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैदेन्नमाप्नुवन्ति येन ब्रह्मोपासते अन्नगुह्यभूतानां ज्येष्ठम्
तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते चातान्यन्नेन वर्धन्ते अद्यते त्रिजभूतानि तस्मादन्नन्तरुच्यत इति तस्मात् एतस्मादन्नरसमयात् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणन् देवा अनुप्राणन्ते मनुष्याः पशवश्चये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् प्राणमयात् अन्योऽन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः ऋक्दक्षिणः पक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणा विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मान्मनोमयात् अन्योऽन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः कृतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा सः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञाने यज्ञं तनुते कर्माणि तनुते पिता विज्ञानं देवाः सर्वे तस्य ज्येष्ठमुपासते विज्ञानं ब्रह्मचेत् वेद तस्मात् सेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् विज्ञानमयात् अन्योऽन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा पद्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तस्मन्नेव स भवति असद्ब्रह्मेति वेद चेत्
अस्ति ब्रह्मेति चेद्वेद स्वन्तमेनन्ततो विदुरिति तस्येष एव शारीर आत्मा यः पूर्वस्य अथातो न प्रश्नाः उता विद्वानमुल्लोकं प्रेत्य कश्चन गच्छति राहो विद्वानमुल्लोकं प्रेत्य कश्चित् समश्नुता कामयता बहुस्यां प्रजायेते सतपोदप्यता सदपस्तप्ता तत्सृष्ट्वा तदेवानुप्रविशत तदनुप्रविश्य सत्यत्यक्षा भवत निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असत्त्वा इदमग्रासीत ततो वै सदजायत तदात्मानग्रस्वयमकुरुत तस्मात् तत्सकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः रसगह्येवायं लब्ध्वानन्दे भवति को ह्येवान्यार्कप्राण्यात् तस्य आकाश आनन्दो न स्यात् एष ह्येवानन्दयाते यदा एवेद एतस्मिन् न दृश्येनात्मे निलयने प्रतिष्ठां विन्दते ततसो भयं गतो भवति यदा एवेद एतस्मिन् न दरमन्तरं कुरुते अतदस्य भयं भवति तत्त्वेव भयं विदुषो मन्वादिस्य तरप्येष श्लोको भवति भीषास्मात् तत्त्ववते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च प्रत्यर्धावते पञ्चम इति सैषानन्दस्य मे मागुंसा भवति युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रयस्य च कामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं पितॄणां चरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमाजानजानान् देवानामानन्दाः स एकः कर्मदेवानान् देवानामानन्दः ये कर्मणा देवानभियन्ते श्रोत्रियस्य च कामः तस्य ते ये शतं कर्मदेवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः
श्रोत्रियस्तराकामः तस्य ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामः तस्य स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवं विद अस्माल्लोकात् प्रेत्या एतमन्नमयमात्मानमुपसङ्क्रामते एतं प्राणमयमात्मानमुपसङ्क्रामते एतं मनोमयमात्मानमुपसङ्क्रामते एतं विज्ञानमयमात्मानमुपसङ्क्रामते एतमानन्दमयमात्मानमुपसङ्क्रामते तरभ्येतश्लोको भवते यतो वाचो निवर्तन्ते अप्राप्य सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चनेते एतकुम्भवावन तपते किमहकुं साधुना करवम् किमहं पापमकरवमिते स य एवं विद्वानेते आत्मानः शृणुते उभे वेश एते आत्मानः शृणुते एवं वेद इत्युपनिषत् सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै यस्मिनावहे तमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः गुर्वैवारुणिः वरुणं पितरमुपससार अधेः भगवो ब्रह्मेते तस्मात् एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तकुम्भोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ते यत्प्रयन्तविदं विदन्ते तद्विज्ञातस्व तद्ब्रह्मेति सतपोतप्यता सतपस्तप्त्वा अन्नं ब्रह्मेत्यजानात् अन्नाथ्येव कल्प्यमानि भूतानि जायन्ते तन्नेन जातानि जीवन्ते अन्नं प्रयन्त्यविदं विदन्ते ते तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधेः भगवो ब्रह्मेति तकुम्भोवाच तपसा ब्रह्मविज्ञातस्व तपो ब्रह्मेति सतपोतप्यता सतपस्तप्त्वा प्राणो ब्रह्मेत्यजानात् प्राणाध्येव कल्प्यमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ते प्राणं प्रयन्तविदं विदन्ते ते तद्विद्याय पुनरेव वरुणं पितरमुपससार अधेः भगवो ब्रह्मेति तकुम्भोवाच तपसा ब्रह्मविज्ञातस्व तपो ब्रह्मेति सतपोतप्यता सतपस्तप्त्वा मनो ब्रह्मेत्यजानात् मनसोऽध्येव कल्प्यमानि भूतानि जायन्ते मनसा जातानि जीवन्ते मनःप्रयन्तविदं विदन्ते ते तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधेः भगवो ब्रह्मेति तकुम्भोवाच तपसा ब्रह्मविज्ञातस्व तपो ब्रह्मेति सतपोतप्यता सतपस्तप्त्वा विज्ञानं ब्रह्मेत्यजानात् विज्ञानाध्येव कल्प्यमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ते विज्ञानं प्रयन्तविसंविशन्ते ते तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधेः भगवो ब्रह्मेति तकुम्भोवाच तपसा ब्रह्मविज्ञातस्व तपो ब्रह्मेति सतपोतप्यता सतपस्तप्त्वा नन्दो ब्रह्मेत्यजानात्
आनन्दाध्येव कल्प्यमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं त्वयन्तमिदं विदन्ति ते सैषा भार्गवे विद्या रमे ब्राह्मन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्दादो भवति महान् भवति प्रजया पशुभद्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्ननिन्द्यात् तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणप्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्दादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्नपरिरक्षेत तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सुज्योतिप्रतिष्ठितं ज्योतिश्शापः प्रतिष्ठिता तदेतदन्नबन्धे प्रतिष्ठितं स य एतदन्नबन्धे प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुवर्पेत तद्व्रतं पृथिवी अन्नम् आकाशोन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्दादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चन वसतौ प्रत्याचक्षित तद्व्रतं तस्माद्यया कया च विधया बहुपन्नं प्राप्नुयात् अराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतो अन्नगौराद्धम् सुखतोऽस्मा अन्नगौराध्यते एतद्वै मध्यतो अन्नगौराद्धम् मध्यतोऽस्मा अन्नगौराध्यते एतद्वा अन्ततो अन्नगौराद्धम् अन्ततोऽस्मा अन्नगौराध्यते य एवं वेद क्षेम इति वाचे योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषे समाज्ञाः अत दैवेः प्रप्तिरिति वृष्टौ बलमिति विद्युते यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे तत्प्रतिष्ठेत्युपासीत निष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मल इत्युपासीत मानवान् भवति तन्नम इत्युपासीत तं यन्ते अस्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मण परमर इत्युपासीत पर्येणं म्रियन्ते त्रिवन्दः सपत्नाः पर्ये प्रिया भ्रातृव्याः शयश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवं विद अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतं प्रियमात्मानमुपसङ्क्रम्य
एतं मनोमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्यकामरोऽप्यनुसञ्चरन् एतत्सामगायन्नास्ते हा ऊहा ऊहा ऊ अहमन्नमहमन्नमहमन्नम् अहमन्नादो ओहमन्नादो ओहमन्नादः अहग्गश्लोककृत अहमस्मि प्रथमजारुतास्य पूर्वं देवेभ्यो अमृतस्य न भाइ यो मा ददासि तैरेव मा स्वाहा अहमन्नमन्दमनन्दमामि अहं विश्वं भुवनमभ्यभवां सुवर्णज्योतेः य एवं वेद यत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिर्गुं जगमनुप्रविष्टं प्रजापतिश्चरति गर्भे अन्तः यस्मिन् निरगुं सञ्चवितैति सर्वै यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तनुभव्यमाप्यदं तदक्षरे परमे व्योमन् येन व्रतं खञ्च दिवं महीं स येनादित्यस्तपति तेजसा भाजसा च ध्रुवन्तस्य पुत्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यदप्रसूता जगदप्रसूतितो येन देव व्यचसर्ज भूम्या यदोषधेभि पुरुषान् पशोगश्च विवेश भूतानि चराचराणि अतः परं नान्यदनीयसकुं हि परात् परयन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणन्दमसः परस्तात् तदेवर्तन्ततु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टाकूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेव तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म ददापस्य प्रजापतिः सर्पेन्निमेषादग्निरेविद्यतः पुरुषादधे कलामुहूर्ता काष्ठाहोरात्राश्च दर्पजः अर्धमासा ऋतवः संवत्सरश्च कल्पन्ता स आपप्रदुःखे उभे इमे अन्तरिक्षपथो सुवः नैनमूर्ध्वन्नतिर्यं चन्दमध्ये परिदग्धवद यदस्येषे कश्चन नाम महत्यजः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनसा विक्लुप्तो य एनं विदर्मृतास्ते भवन्ति अभ्यः सम्भूतो हिरण्यगर्भैर्दष्टौ एषैरेव प्रदिशोद सर्वा पूर्वो हि जातः स उगर्भे अन्तः
सविजायमानस्य निश्रवण प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो हस्त उत विश्वतस्पाद सम्बाहुभ्यां नमति सम्पदत्वेद्या वा पृथिवी जनयन् देव एकः वेदस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीडम् यस्मिन् निरगुंसन् च विचेकपुंस ओत प्रोतश्च विभक्तजासो प्रदत्पोषे अमृतन्न विद्वान् गन्धर्वो नामनि त्रीणि पदानि हता गुहासु यस्तद्वेद सवितो पिता सता न बन्धुर्च निता सविधाता सामानि वेद भुवनानि विश्वा अमृतमानसाना स्तुते ये धामान्यभ्यैरयन्ता परिद्या वा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः कृतस्य तन्तुं विददं विसृत्य तदपश्यत्परमवत्प्रजासो परेत्य लोकान् परेत्य भूतानि परेत्य सर्वादिशोदिदश्च गजापदप्रदपजारुतस्यात्मनात्मानमभिदं बभूव सदसस्पतिमत्पदं प्रियमिन्द्रस्य काम्यम् सनिमेधामयासिदम् उद्देप्यस्वजातवेदोपघ्नं निररतिम्बमा पशोगश्च मह्यमावह जीवनं च दिशो दिशाम् मानो हि पुंसेज्जातवेदो कामश्वं पुरुषं जगतो अबिभ्रदग्न आगहिष्ययामा परिपातया पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे पक्षाय धीमहि तन्नो गरुडः प्रचोदयात् आत्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जनकाय विद्महे तीक्ष्णदग्गस्त्राय धीमहि तन्नो नारसिंहः प्रचोदयात् रात्र्य विद्महे महद्गजकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् जनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं दूर्वादस्वप्ननाशिनी काण्डात् परोहन्ते परुष परे देवानो दूर्वे प्रतनुसहस्रेण शतेन च या शतेन प्रतनोति सहस्रेण विरोहसे तस्या आस्ते देवेष्टके विदेम हविषा वयम् रथक्रान्ते विष्णुक्रान्ते वसुन्धरा
शिरसा धारयिष्यामि रक्षस्वमां पदे पदे भूमिर्धेनुर्धरणे लोकधारिणे उद्धृतास्य वराहेण कृष्णेन शतबाहुना प्रत्येके हनमे पापय्यन्मया दुष्कृतं कृतम् प्रत्येके ब्रह्मरक्तासि काश्यपेनाभिमन्त्रिता प्रत्येके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम् प्रत्येके प्रतिष्ठिते सर्वं तन्मे निर्णुत प्रत्येके तया हतेन पापेन गच्छामि परमां गतिम् यत इन्द्रभयामहे ततो नो अभयं कृधे मघवन् शक्तिरवतन्न ऊतये विद्विजो विमृतो वशे स्वस्तिदा विगत्पतिर्वृत्रः विमृतो वशे उषेन्द्र पुर एतुनस्वस्तिरा अभयं करः स्वस्ति न इन्द्रो बुद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्षो अरिक्तरेमि स्वस्ति नो बृहस्पते ददातु पापमा तमन्यस्त्रबलप्रवर्मादुनिष्टिभे वाञ्छरुमाकुन्द्रदेशे स्वभो विश्वान्यतसावनानिनात्वागिन्द्रं प्रतिमानानि देवुः प्रथमं पुरस्ताद्देवतः स्वरुषो सपुत्न्या उपमा अस्य विष्ठास्ततश्च यो दिवसतश्च विवः शुक्ला प्रतिविभवान् वृक्षरा निवेशने यच्छानः शर्म सप्रथाः द्वारान्दुराधर्षान् विद्धभट्टाङ्गरेषणे ईश्वरे गुं सर्वभूतानां तामिह भव्ये श्रियम् श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो विष्णुमुखा वै देवाश्चन्द्रविरिमा लोकाननपदय्यवक्षरयन् अहम् इन्द्रो वज्रबाहुः षोडशेरत्नयच्छतो स्वस्ति न भगवा करोतु हन्तु पापानियोऽस्माद्वेष्टे शोकानस्मरणं कृणु हि ब्रह्मणस्पते रक्षेवन्तय्य औषधम् शरीरे यद्यशबलं कुसेदं तस्मिन् सेदतयोऽस्मान् वेत्ते चरणं पवित्रं विपदं पुराणे येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूता अतिपाप्मानमरातिन्दरेव इन्दसगणो मरुद्भिः सोमं व्यववृत्रहंक्षोरविद्वान् सहिषत्सूपं रपमृथोऽनुतस्ताथा भयं कृणु हि विश्वतो नः सुमित्रा न आप ओषधयः सन्तु दुर्मित्रः तस्मै भूयासुभ्योऽस्मान् वेष्टयं च वयं विष्मः आवादनयो भुवस्तान महेणाय दक्षते यो वश्यवदमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जन्वथा आपो जलयता जनः कृष्णवर्णं वरुणं प्रपद्येते यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तो पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्ये नमोऽर्कः
यदपां क्रूरै यदमेध्यै यदशान्तन्तरवगच्छदात् हत्यासनादते पालात् गच्छ उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आह्यवमर्षतो सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नागस्य पृष्ठमारुह्य गच्छेत् ब्रह्मसलोकताम् यश्चाप्सुवरुणस्य पुनात्वगमर्षणः इमं मे वरुण सरस्वती सुतद्रस्तोमकुंसदतापरुष्णिया असिग्निया मरुद्भुजे वितस्तयाद्येकेय शृणुष्यादिशोभया जञ्चाभे भात्यपसो ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशे सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयत दिवं च पृथिवीं चान्तरिक्षमथो सुवः यत्पृथिव्यां रडस्तवान्तरिक्षे विरोदसे विभागस्तदापो वरुणः पुनात्वगमर्षणः पुनातु वरुणः पुनात्वगमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृता लोकालेश मृत्योर्हिरण्मयम् द्यावा पृथिव्योर्हिरण्मय पुंसः कश्चित् पुंसुवः स नस्तु वस्य पुंसिराधे आध्वन्वलति ज्योतिरहमस्मे ज्योतिर्ज्वलति ब्रह्माहमस्मे योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जोऽस्मि स्वाहा अकार्यकार्यवकीर्णे स्वेन भ्रूणः गुरुतल्पगः वरुणोपामगमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रवलन्ति धीराः आक्रान् समुद्रप्रथमे विधर्मं जयन् भुवनस्य राजा वृषा पवित्रे अभिसानो अभ्ये बृहत् सोमो वा सुवान इन्दुः शातवेदसे यतो निदहाति वेदः सरपर्षदति दुर्गाणि विश्वानावे वसुन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्ते वैरोचरें कर्मफले विदुष्टाम् दुर्गान् देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्ति भरत दुर्गाणि विश्वा पोश्च पृथ्वे बहुलान उष्णे भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावादुरिता अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूना वृतनाजित पुंसः मानमुग्रमग्निकुम्भुवेम परमात् सतस्तात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितादग्निः प्रत्नाशिकमेड्यो अध्वरेषु सनाचहोत नव्यश्च सत्से स्वाञ्च आग्ने तनवं विप्रयस्व
अस्मभ्यञ्जसो भगवायजस्व गोभिर्जुष्टमयजो निरिक्तन्तवेन्द्रविष्णो ननु सञ्चरेम नाकस्य पृष्ठमभिसंवसा नो वैष्णवे लोक इह मादयन्ताम् पृथिव्ये स्वाहा भुवोन्नं वायवेऽन्तरिक्षाय स्वाहा सुवरन्नमादित्याय दिवे स्वाहा भूर्भुवः सुवरं चन्द्रमसे ऋग्भ्यः स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरं नमो भूरग्नये च पृथिव्ये स्वाहा भुवो वायवेऽन्तरिक्षाय स्वाहा सुवरादित्याय दिवे भूर्भुवः सुवश्चन्द्रमसे ऋग्भ्यः स्वाहा देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरं नमो भूरग्नये च पृथिव्ये च वहते च स्वाहा भुवो वायवे च अन्तरिक्षाय च महते च स्वाहा सुवरादित्याय च दिवे च महते भूर्भुवः सुवश्चन्द्रमसे च नक्षत्रेभ्यश्च ऋग्भ्यश्च महते च स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवर्णहरो पाहिनो अग्न एनसे स्वाहा पाहिनो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं बाहिरदग्रतो स्वाहा पाहिनो अग्न एकया पाह्युतद्वितीयया पाह्योर्जन् प्रतीयया वाहकेर्वृत्तदुर्गर्वसो स्वाहा यत्सन्नदां शवो विश्वरूपश्चन्दो कश्चन्दागस्या विवेशा सतागुं शक्यः पुरोवाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रयाय नमो देवेभ्यः सदा पितृभ्यो भूर्भुवः सुवः नमो ब्रह्मणे धारणं मे अस्मदिराकरणं धारयता भूया सङ्कर्णयो माक्ष्योध्वं भवामुष्य ॐ स्वतन्तपश्चान्तपोतमस्तपोतमस्तपोदानन्तपो भूर्भुवः सुवर्ब्रह्मैतरुपाश्चैतस्तवः यथा वृक्षस्य दम्भुष्करस्य दूरः गन्धो वा एवं पुण्यस्य कर्मणो दूरा गन्धो वा यथा सिधारां कर्तेव हितामभक्रामे यद्युवे युवे हवः विह्वयिष्यामि कर्तं वदिष्यामि एवममृतादात्मानं जुगुप्सेत अणोरणीयां महतो महीयानात्मा गुहायां निहितोऽस्य गन्धोः समक्रदं पश्यदवेतशोको धातुप्रसाद महिमानमीशं सप्त प्राणाः प्रभवन्ति तस्मात् सप्ताद्यजः सविरः सप्त जिह्वाः सप्त इमे लोकाय सुतरन्ति प्राणा गुहाशयां निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वेऽस्मात् वन्दे सुन्दवः सर्वरूपाः अतश्च विश्वा ओषधयो रसा चयेनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवे कवीनां सर्वप्राणां महिषो मृगाणां श्येनो
गृध्राण गस्वदरवनान सोम पवित्रमत्ते तिरेभन्ना गजमे कालोहित शुक्ल कृष्णां बह्वीं प्रजां जनयन्ति पुंसरूपाम् अजोज्ञकोतसमानो नुदेते दहात्येनां भुक्तभोगामयो पुंसश्रुतिषत्पशुरन्तरिक्षसद्भोतामे दिशदतिथिर्पुरोणसत् नृषत्परसदृतसद्व्योमसदत्या गोजारुतजा अत्रिजारुतं बृहत निमिक्षरे घृतयं त्रयोनिर्घृते श्रुतमृतमुवस्य राम मधुभागुम् उदारदुभागुं शुनासममृतत्वमाट रतस्य नामगच्छयदस्य लक्ष्मा देवानाममृतस्य नाभिः वयं नाम प्रप्रवामा घृतेनास्मन यत्ने धारयामा नमोभिः उपब्रह्मार्जुनवक्षस्य मानन्ददश्वङ्गोवमेत् गौर एतत् चत्वारि शृङ्गाद्वयो अस्य बाला द्वे शीर्षे सप्तस्तासो अस्य त्रिधा बद्धो वृषभो रोरवेच महो देवो मर्यामुङ्गाविवेश त्रिदां पणभिर्पुष्यवानं कविदेवासो घृतमिन्द्रयुन्दन् इन्द्र एकं सूर्य एकं जजानवेनादेकगस्तदया यो देवानां प्रथमं पुरस्ताद् विश्वाजयो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमान् पुंसनो देवः शुभया स्मृत्याः संयुनक्तो यस्मात् परमस्य किञ्चिद्यस्मात् नाणीयो लज्जायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवि तिष्ठत्ये वेदं पूर्णं पुरुषेण सर्वम् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते तद्जनयो विशन्ते वेदान्तविज्ञानसुनिश्चितात्मा सन्न्यासयोगाचरयन् शुद्धसत्त्वाः ते ब्रह्मलोके त्वपरान्तकाले परामृता परिमुच्यन्ति सर्वे दह्रं विपापं परमेष्वभूते यत्पुण्डरीकं पुरमध्यगस्तम् तत्रापि रङ्गगलं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतेन यः परस्वमहेश्वरः सह नौ भुनक्तु सह वीर्यङ्करवावहै तस्मिन्नावधे तमस्त्वमा विद्विषावहै ॐ शान्तिः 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 हरिः ॐ यो वा अश्वस्य मेध्यस्य शिरो वेदशीर्षण्वान् मेध्यो भवत्युषा वा अश्वस्य मेध्यस्य शिरः सूर्यश्चक्षुर्वातः प्राणश्चन्द्रमाः श्रोत्रं दिशपादा अवान्तरदिशाः पर्षवो रात्रेर्निमेषोऽर्धमासाः पर्वाणि मासाः सन्धानान् ऋतवोऽङ्गानि संवत्सर आत्मा रश्मि
स्मयः केशा नक्षत्राणि रूपन्तारका अस्थानि नभो गुंसान्योषधयो लोमानि वनस्पतयो बाला अग्निर्मुखं वैश्वानरो व्याप्तगुं समुद्र उदरमन्तरिक्षं वायुर्द्या वा पृथिवी आण्डौ ग्रावाशे पस्सो मोरेतो यज्जन्यभ्यते तद्विज्योतते यद्विदोनुते तत्स्तनयति यन्मेहति तद्वर्षति वागेवास्य वागहर्वा अश्वस्य जायमानस्य महिमा पुरस्ताज्जायते रात्रिरेनं महिमा पश्चादनुजायत एतौ वै महिमानावश्वमभितः सम्बभूव सुरहयो देवानवहदर्वासुरान् वाजे गन्धर्वानश्वो मनुष्यान् समुद्रो वा अश्वस्य योनिः समुद्रो बन्धुः गावो योनिः समुद्रो बन्धुः ॐ आभिर्गेर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भूये क्षमाजो अधदे स्यामा ब्रह्म प्रावानिष्मदन्नो माहासीत ॐ शान्ति शान्ति शान्तिः हरिः ॐ अचास्य पीतवर्णस्याद्यचुर्वेदोक्षसूत्रधृग वामे कुलिशपाणिस्तु भूतितो मङ्गलप्रदः वेदः शिवः शिवो वेदो वेदाध्यायी सदाशिवः तस्मात् सर्वप्रयत्नेन वेदमेव सदा जपेत श्रीजगदम्बार्पणमस्तु।